एनाक्षरसमानमानमतिगम्यमहेश्वरात्कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेय नमः। श्रोत्रारन्ते चणैर्गुण्यैर्महर्षिभिरहर्दिवं तुष्टोयमानोऽप्यगुणो विभर्विजयते तराम्। पूर्वकृदन्तप्रकरणे अस्माभिः क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरुद्धपाण्ठबाढानि मन्थमनस्तमसत्तावस्पष्ट स्वरानायासभृशेषु इति सूत्रपर्यन्तम् इति पर्यन्तम् अधीतं वर्तते। अग्रे अस्माभिः अध्येतव्यमस्ति धृशिषसी वयात्ये इति सूत्रं। धृशिषसी वयात्ये इति द्विपदं सूत्रं निपातनमनेन सूत्रेण क्रियते। धृशिश्च शशिश्च धृशिषसी इतरेतरयोगद्वन्द्वः, वैयात्ये इतरेतरयोगद्वन्द्वः प्रथमा विभक्ति द्विवचनं, वैयात्ये इति सप्तमी विभक्ति एकवचनं। धृषि इत्यत्र निधृषा प्रागल्भ्ये इति धातुः स्वीक्रियते। शासु शसु शसि इत्यनेन शसु हिंसायाम् इति धातुः स्वीक्रियते। वियातः नाम अविनीतः, तस्य भावः वैयात्यं, तस्मिन् वैयात्ये इति नाम अविनीते निष्ठायाम् अविनये एव एतौ अनिटौ स्तः। अविनये नाम विनीततायाः अभावः, यत्र तत्र एतयोः धात्वोः इडागमः न भवति इति अस्य सूत्रस्य अर्थः। धृष्टः धृषक्ता धृषक्ता इदानीं ष्टुत्वं धृष्टः, इडागमः भवति चेत् धृषितः इति भवति, किन्तु अविनये इदानीम् इडागमः न भवति, धृष्टः। एवमेव विशस्तः इति, अन्यत्र धर्षितः इति रूपं भवति। अन्यत्र तु धर्षितः नाम अविनयितात् अन्यत्र, दृशधातुः क्ता तस्य इडागमः भवति, धृषिता। इदानीम् उदुपदात् अत्र किं निष्ठा कित् न भवति, न भवति चेत् पुगन्तलघुपथस्य चैत्यनेन गुणः भवति, धर्षितः नाम बालात् कृतः इत्यर्थः। एवं विशसितः इति हिंसितः इत्यर्थः। भावादिकर्मणोस्तु वैयात्ये धृशिः नास्ति, भावे आदिकर्मणि च वैयात्ये धृशिः दृशधातुः नास्त्येव अनभिधानात्। अत एव नियमार्थमिदं सूत्रम् इति वृत्तिः। सर्वत्र प्राप्ते नियमार्थं सिद्धे सति आरभ्यमाणो विधिः नियमाय भवति। कः नियमः? वैयात्ये एव दृशधातोः इडागमनिषेधः, भावकर्मणोः अभावे, भावकर्मणोः अनभिधानात् न भवति, भावादिकर्मणोस्तु वैयात्ये दृशिः नास्ति, दृशिः नास्ति इति कृत्वैव नियमार्थम् इदं सूत्रम् इति वृत्तिः। दृशेः आदित्वे फलं चिन्त्यम् इति हरदत्तः। इदानीं निधृषा इत्यत्र आकारस्य इत्संज्ञायाम् आत् इत्यस्य सः आदित्, अतः आदितश्च इत्यनेन इडागमः प्राप्तः। तत्र इदानीं दृशेः आदित्वं न वैयात्ये आदित्वलक्षण इण् निषेधार्थं, यतोहि धृशिषसि वैयात्ये इत्येव तत्र इडागमनिषेधः सिध्यते। नापि वैयात्यात् अन्यत्र आदित्वलक्षण इण् निषेधार्थं, दृशेः वैयात्ये एव इण् निषेधनियमेन ततः अन्यत्र आदित्वलक्षणनिषेध अभावात्। अपि च दृशेः वैयात्ये भावादिकर्मणोः विषये विभाषा भावादिकर्मणोः इति इद्विकल्पार्थमपि न भवति, भावादिकर्मणोः वैयात्ये दृशेः अनभिधानात् इति उच्यते। अतः दृशेः आदित्वं
व्यर्थम् इति हरदत्तस्य मतम्। मादवस्तु भावादिकर्मणोः एव भावादिकर्मणोः अवयात्ये विकल्पमाह। वेदभाष्यकारः माधव माधवीयधातुवृत्तिः इति वर्तते, तत्र सः कथयति भावादिकर्मणोः अवयात्ये विकल्पं वदति, धृष्टं धर्षितं प्रधृष्टः प्रदर्शितः इति तस्य मतम्। अस्तु, अग्रे सूत्रं पश्यामः। दृढस्थूलबलयोः, दृढः स्थूलबलयोः इति पदच्छेदः, द्विपदं सूत्रम्। दृढः इति प्रथमा विभक्ति एकवचनं, स्थूलबलयोः इति सप्तमी विभक्ति द्विवचनम्। दृढः इति निपात्यते स्थूलबलयोः अर्थयोः, स्थूलञ्च बलश्च स्थूलबलौ तयोः स्थूलबलयोः, सप्तमी विभक्ति द्विवचनम्, इतरेतरयोगद्वन्द्वः। अत्र स्थूलशब्दः स्थूलवति वर्तते, स्थूलशब्दात् अर्ष आदिभ्योच् इत्यनेन अच् प्रत्यये स्थूल इति शब्दः भवति। सूत्रार्थः स्थूले बलवति च निपात्यते। तर्हि किं निपात्यते इति परिशील्यमाने, दृह दृहि वृद्धौ इति धातुः वर्तते। एतौ धातौ भ्वादिगणे पठितः पठतः, द्रह कृत निष्ठा इति सूत्रेण क्ता प्रत्ययः, द्रह त इति स्थिते। इदानीम् अर्धधातुके इति प्राप्तः इडागमः, इडभावः अत्र निपात्यते, ततः निष्ठातकारस्य ढत्वं निपात्यते, द्रह ढ इति जातम्। इदानीं हकारस्य लोपः निपात्यते, द्र ढ दृढः इति, यद् दृढः इदितः, यद्यपि अत्र डोडे लोपः इत्यनेन लोपश्चेत् पूर्व ढलोपे पूर्वस्य दीर्घुणः इत्यादि प्राप्नोति स्म, अत्र विचारः व्याख्याने लिखितः, तन्मास्तु, दृढः इति। इदितो न लोपश्च, दृहि इति धातोः निष्ठा इति सूत्रेण कृता प्रत्यये, द्रह्म इति भवति, द्रह्म त, द्रह्म त इति स्थिते। इदानीं पूर्वदेव तस्य इडभावः तकारस्य ढत्वं, हकारस्य लोपः, इदितः न लोपश्च निपात्यते, अत्रापि दृढः इत्येव भवति। स्थूले बलवति च, द्रह्मितः अन्यः, दृहितः अन्यः, दृहितः वर्धितः इत्यर्थः, दृहितः वर्धितः द्रह्मितः इति। अग्रे सूत्रं परौ परिवृढः इति सूत्रम्। परौ परिवृढः, परौ न, प्रभौ परिवृढः इति, प्रभौ सप्तमी विभक्ति एकवचनं, परिवृढः इति प्रथमा विभक्ति एकवचनं, परिवृढः इति निपात्यते। ब्रह्रहिवृद्धौ इति वादिगणे पठितः अयं धातुः, बृहधातुः बृहिधातुश्च। अत्र बृहधातोः निष्ठा इति सूत्रेण क्त प्रत्ययः, ब्रह क्त। इदानीम् अर्धधातुके इति प्राप्तः इडागमः, प्रभौ परिवृढः इति सूत्रेण निपात्यते इडभावः, ततः तकारस्य तकारस्य ढत्वं, परि ब्रह ढ, हस्य लोपः, बृ ढ इति जातं, बृढ, परीति उपसर्गः, परिवृढः परिवृढः। एवमेव ब्रहि वृद्धौ अत्र नलोपः निपात्यते, परिवृढः, उरः ब्रहि वृद्धौ इति वक्तव्यम्, वभयोरभेदः इति। अन्यत्र परिब्रहितः परिब्रह्मितः इति, प्रभौ प्रभुः नाम स्वामी, स्वामिनि परिवृढः इति, तदभावे परिब्रहितः परिब्रह्मितः अथवा परिब्रहितः परिब्रह्मितः इति। अग्रे कृच्छ्रगहनयोः कषः इति एकं सूत्रं। कृच्छ्रगहनयोः
इति सप्तमी विभक्ति द्विवचनम् कषः इति पंचमी विभक्ति एकवचनम् क्रच्छरगहनयोः इत्यत्र क्रच्छरं च गहनं च क्रच्छर गहन गहने इत्र इत्र योगद्वन्द्वः तयोः क्रच्छरगहनयोः कृच्छ्र शब्दः अत्र दुःखे एवं दुःखकारणे च वर्तते कृच्छ्रगहनयोः इति सप्तमी द्विवचनं कृच्छ्रे कृच्छ्रकारणे एवं गहने रूपे अर्थे कषधातोः परे यः निष्ठा इति प्रत्ययः तस्य इडागमः न भवति एवञ्च कृच्छ्रगहनयोः कषः इति सूत्रस्य अर्थः इत्थं फलति कषः निष्ठायाः इण्णः स्यात् एतयोः अर्थयोः कष्टं दुःखं कषधातोः क्ता प्रत्ययः कषत इडाभावः इडागमः न भवति कष्टे अर्थे कृच्छ्रे अर्थे ष्टुत्वं कष ट कष्ट कष्टं दुःखं तत्कारणमपि कष्टं दुःखकारणमपि कष्टं स्यात् कष्टं कृच्छ्रमाभीलम् इति अमरः कष्टः मोहः कष्टः मोहः कष्ट कष्टः मोहः इति तत्कारणस्य उदाहरणमेतत् कृच्छ्रं नाम दुःखं मोहः दुःखकारणम् अतः कष्टः मोहः इति कष्टं शास्त्रं गहनं गहनं वर्तते अत्र दुरवगाहमित्यर्थः कतः कुतः दुरवगाहं तत् गहनं वर्तते शास्त्रम् अतः तत् शास्त्रं दुरवगाहं कष्टं शास्त्रम् अत्रापि कषितमिति न भवति कष्टमित्येव ष्टुत्वं कषितमन्यत् अन्यत्र तु कषितम् अन्यत्र नाम कृच्छ्रगहनयोः अर्थयोः भिन्ने अर्थे किं भवति कषितम् इति भवति अग्रे घुषिरविशब्दने इति सूत्रं घुषिः अविशब्दने इति पदच्छेदः द्विपदं सूत्रं घुषिः इति प्रथमा विभक्ति एकवचनम् अविशब्दने इति सप्तमी विभक्ति एकवचनम् अत्र घुषिः इति इक्ष्टिपौ धातुनिर्देशे इति सूत्रेण स्तिपानिर्देशः पूर्वसूत्रात् निष्ठायामिति अनिट् इति च अनुवर्तते घुषिः निष्ठायाम् अनिट् स्यात् अविशब्दने अर्थे शब्देन अभिप्रायप्रकाशनं विशब्दनम् इत्यर्थः शब्देन अभिप्रायप्रकाशनं शब्दं कृत्वा अभिप्रायकथनं यद्वर्तते तत् विशब्दनं तत् अभावः अविशब्दनं शब्देन अभिप्रायप्रकाशनाभावः साक्षात् कथनम् अविशब्दनं तत्र घुषधातोः निष्ठायाः इडागमः न भवति घुषिः निष्ठायाम् अनिट् स्यात् घुष्टारज्जुः इति घुषधातोः क्ता प्रत्ययः ष्टुत्वं घुष्टारज्जुः अविशब्दने किं घुषितं वाक्यम् अत्र वाक्यं यद्वर्तते तत् शब्देन अभिप्रायप्रकाशकं वर्तते अतः विशब्दनमत्र अस्ति इति कृत्वा अत्र इडागमः भवति अविशब्दने किं घुषितं वाक्यम् अविशब्दने इति नास्ति चेत् घुषि इत्यस्य सर्वदा निष्ठायाः इडभावः एव स्यात् किन्तु तथा न अविशब्दने अविशब्दने नाम यत्र शब्दः वर्तते शब्देन अभिप्रायसूचनं वर्तते तत्र इडागमः भवतु इत्येतदर्थम् अविशब्दने इति सूत्रे उक्तं शब्देन प्रकटीकृत अभिप्रायम् इत्यर्थः अग्रे अर्धेः संनिविभ्यः इति सूत्रम् अर्धेः इति
अर्धगतौ याचने चेति धातोः इकस्तिपो धातु निर्देशे इति वार्तिकेन स्तिप इका निर्देश क्रियते अर्धिः तस्मात् अर्धेः पंचमी विभक्ति एकवचनम् सन्निमिभ्यः समश्च निश्च विश्च सन्निवयः तेभ्यः सन्निमिभ्यः सन्निवि इत्येतत् पूर्वात् अर्धेः निष्ठायाः इण् स्यात् इति अस्य सूत्रस्य अर्थः सम् इति उपसर्गपूर्वक अर्धधातोः निष्ठाक्तप्रत्यये सम् अर्ध त इति स्थिते इदानीं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रेण निष्ठातकारस्य एवं पूर्वदकारस्य च नत्वं प्राप्नोति सम् अर्न न इति जातम् इदानीं ऋषाभ्यां नोणसमानपदे इत्यनेन णत्वं ततः प्रत्ययभाषायां नित्यम् इत्यनेन पुनः ष्टुत्वं किं जातं समर्णः समर्णः इति रूपं सिद्ध्यति अत्र इडागमः प्राप्तः अर्धधातुक इति अर्धे सन्निविभ्यः इति सूत्रेण इडागमः निषिध्यते एवं न्यरणः नीति उपसर्गपूर्वक अर्धधातोः क्ता प्रत्ययः अर्धाभ्याम् इत्यनेन द्वयोः तकारदकारयोः नत्वं ततः नत्वं ष्टुत्वं न्यरणः एवमेव व्यरणः अर्धितः अन्यः केवल उपसर्गपूर्वपद अर्धधातुः न केवलम् अर्धधातुः वर्तते तदानीं तु अर्धितः इत्येव अभेश्चाविदूर्ये इति अपरं सूत्रम् अभेः च अविदूर्ये आविदूर्ये इति पदच्छेदः त्रिपदं सूत्रम् अभेः इति पञ्चमी विभक्ति एकवचनम् अभि इत्यस्मात्यर्थः च इति अव्यये आविदूर्ये अविदूरस्य भावः आविदूर्यं तस्मिन् आविदूर्ये आविदूर्ये अर्थे गम्यमाने अभेः परः अर्धिः अनिट्कः इति अस्य सूत्रस्य अर्थः सामीप्ये इत्येव वक्तुं शक्यते अविदूर्येति आविदूर्येति कुतः अभेश्च सामीप्ये एवं सिद्धे आविदूर्ये इति यदुक्तं तत् अनतिदूरस्य अप्रसङ्गः स्यात् अनतिदूरस्य अप्रसङ्गः स्यात् तत् मा भवतु अनतिदूरस्यापि सङ्ग्रहः भवतु इत्येतदर्थम् आविदूर्ये इति सूत्रे उक्तं वर्तते अभि इति उपसर्गपूर्वक अर्धधातोः ता अभि अर्ध ता इदानीं मृदाभ्याम् इत्यनेन उभयत्र तकारदकारदकारयोः नत्वं नत्वं स्तुत्वं किम् अभ्यरणं नातिदूरम् आसन्नं वा नातिदूरम् आसन्नं वा इति अग्रे नेरध्ययने वृत्तं नेः अध्ययने वृत्तम् इति पदच्छेदः त्रिपदं सूत्रं नेः इति नि इति प्रत्ययस्य पञ्चमी विभक्ते एकवचनं नेः इति अतः प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणम् इत्यनेन तदन्तविधिः भवति ण्यन्तात् इति वृत्तं ऋतुवर्तन इति धातुः अत्र गृह्यते ण्यन्तात् वृत्तेः ऋतुवर्तन इति धातोः तस्य इडभावः निलुक्च अधीयमाने अर्थे निपात्यते ण्यन्तात् ऋतुवर्तन इति धातोः ण्यन्तात् तस्य इडभावः एवं निलुक्च अधीयमाने अर्थे इति ऋतुवर्तन इति धातोः णिच् हेतुमति च इति सूत्रेण णिच् वृत् इ वर्ति इति जातम् इदानीं सनाद्यन्ता धातवः इति सूत्रेण वर्ति इत्यस्य धातुसंज्ञा ततः निष्ठा इति सूत्रेण ता प्रत्ययः वर्ति त इति अस्ति इदानीं ण्यन्तात् वृत्तेः तस्य इडभावः अर्धधातुकस्य इड्वलादेः इत्यनेन इडागमः प्राप्तः प्राप्ते तदभावः निलुप्च
वर्ति इत्यत्र नेत्यस्य लुक् भवति। तन्निमित्तीकृत्या यः उपधा गुणः प्राप्तः सोऽपि इदानीं निवर्तते व्रत इति जातम्। व्रत ता व्रतम् छन्दःशास्त्रेण व्रतम् छन्दःशास्त्रेण व्रतम् छन्दःशास्त्रेण सम्पादितम् इत्यर्थः। छन्दःशास्त्रेण सम्पादितम् अध्ययनरूपमस्ति अत्र। अधीतमिति यावत् सम्पादितं नाम अधीतं, छन्दःशास्त्रेण वृत्तं सम्पादितम् अधीतम् इति। अन्यत्र तु वर्तिता रज्जुः इत्येव, अन्यत्र तु वर्तिता रज्जुः। सूत्रे अध्ययन इति शब्दः कर्मणि ल्युडन्तः। अग्रे सूत्रं श्रुतं पाके इति। श्रुतं पाके इति पदच्छेदः, द्विपदं सूत्रं। श्रुतम् इति प्रथमाविभक्ति एकवचनं, पाके इति सप्तमी विभक्ति एकवचनं। पाके रूपे अर्थे, श्रापाके इति धातुः, अयं भ्वादिगणे घटादिषु पठितः, तस्मात् हेतुमत् निच् प्रत्ययः भवति। श्रा इ पुगागमे श्रापि, मित्वात् मिताम्रस्वः इत्यनेन ह्रस्वे शिरपि इति भवति। अतः अत्र श्रुतम् इत्यत्र श्राति श्रपयत्योः धात्वोः ग्रहणं कर्तव्यं। श्रापाके एवं श्रापाके इत्यस्य णिचि श्रप श्रपि इति, श्राति श्रपयत्योः कृते श्रुभावः निपात्यते। क्षीरहविषोः पाके, क्षीरहविषोः पाकरूपे अर्थे, श्रुतं क्षीरं। श्रा धातोः क्ता प्रत्ययः, श्रा इत्यस्य श्रुभावः, श्रुतं श्रुतं क्षीरं। स्वयमेव विक्लीन्नं, स्वयमेव पक्वं वा इति तस्य अर्थः। एवमेव श्रपि इत्यस्य, श्रपि इत्यस्मात् क्ता प्रत्यये तस्य श्रुभावः निपात्यते, श्रुतं। क्षीरहविर्भ्याम् अन्यत् तो श्राणं श्रपितं वा, अन्यत्र तो श्राणं श्रपितम् इत्येव, तत्र श्रुभावः न निपात्यते। श्राणं श्रपितं, श्राण श्रा त संयोगादेरातो धातुरण्वतः इत्यनेन निष्ठातकारस्य नकारः, ष्टुप् णत्वं नकारः, तकारस्य नकारः ततः णत्वं, श्राणं श्रपितं वा इति। विकल्पेन तत्र इडागमः भवति, इडागमः न भवति चेत् श्राणम्, इडागमः भवति चेत् श्रपितम् इति भवति। अत्र क्षीराज्यहविषां श्रुतम् इति अमरस्य तु प्रमाद एव, क्षीरहविषोः इति वार्तिकविरोधात् इति व्याख्याने वर्तते, भवतु। अग्रे वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इति सूत्रं। नेरध्येने वृत्तम् इति सूत्रात् अत्र णेः इति अनुवर्तते, दमु शमु उपशमे इति एतौ द्वौ धातु दान्तशान्त इत्यत्र गृह्यते। पूर्ण इत्यत्र पूरी आप्यायने इति धातुः ण्यन्तः स्वीक्रियते। तदनन्तरं वा दान्तशान्तपूर्णदस्त इति दसु उपक्षये इति धातुः, ण्यन्तात् ण्यन्तधातुः स्वीक्रियते। एवं स्पर्श बाधने इति धातुः, तदनन्तरं छद अपवारणे इति धातुः, ण्यन्तः स्वीक्रियते। द्विपदं सूत्रं वा दान्तशान्त पूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इति पदच्छेदः, वा इति विकल्पार्थकमव्ययं, दान्तश्च शान्तश्च पूर्णश्च दस्तश्च स्पष्टश्च छन्नश्च ज्ञप्तश्च, एतेषाम् इतरेतरयोगद्वन्द्वः। दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इति भवति, एते णिचि निष्ठान्ताः वा निपात्यन्ते इति। किम् अत्र दमु शमु उपशमेति धातोः निष्ठा
ण्यन्तात् निष्ठा दमु शमु दमि एवं शमि ता इडागमः प्राप्तः इडाभावः निपात्यते अनुनासिकस्य क्विझलोः ङिति इत्यनेन दीर्घः निलोपस्तु अत्र स्थानिवद्भावेन आनेतुं न शक्यः निपातनात् दीर्घविदौ सः निषिध्यते एवं दान्तः एवमेव शान्तः ततः पूरी आप्यायने इति धातुः ण्यन्तात् पूरी क्ता प्रत्ययः इडागमः प्राप्तः अर्धधातुक इति तदभावः निपात्यते निलोपः निपात्यते पूर् ता रदाभ्यां निष्ठातु इत्यनेन नत्वं ततः णत्वं पूर्णः नद्याख्यापृमूर्च्छेमदाम् इत्येव सिद्धे पूर्णग्रहणं व्यर्थम् इति वक्तुं न शक्यते तत्र पूरी धातोः ण्यन्तात् पूर्णरूपार्थत्वात् तदनन्तरं दसु उपक्षये इति धातुः तस्मात् ण्यन्तः इडभावः निपात्यते दसि ता दसि ता अर्धधातुक इडागमः प्राप्तः तदभावः निलोपश्च निपात्यते इदानीं दस् इति जातम् अतोपदायाः इत्यनेन उपदावृद्धिः अभावोपि निपात्यते निचं निमित्तीकृत्य उपदावृद्धिः प्राप्ता आसीत् तदभावोपि निपात्यते दस्तः इति दस्त अग्रे स्पश बाधने ण्यन्तात् क्ता प्रत्ययः स्पाशि इति अस्ति क्ता प्रत्ययः इडभावः उपदावृद्ध्यभावः निलोपः स्पश ता स्पष्टम् इति ततः स्पष्ट छन्न छद अपवारणे इति धातुः छदि इत्यस्मात् छादि इत्यस्मात् ता इदानीम् अर्धधातुक इति इडागमः प्राप्तः इडभावः निलुप् निलोपः वृद्ध्यभावश्च निपात्यते तदानीं छद् ता छद् न छन् न छन्नः इति हृदाभ्यामिति तकारस्य नकारः छद् दकारस्यापि नकारः तदनन्तरं ज्ञपदातोः ज्ञपदातोः निचि ज्ञापि इति भवति ज्ञपमिच्च इति चुरादिण्यन्तात् क्ता प्रत्ययः ज्ञपमिच्च इति चुरादिण्यन्तात् क्ता प्रत्ययः क्ता प्रत्ययः ज्ञपि इति अस्ति इदानीम् अयं मित् इडभावः ज्ञपि क्ता इडागमः प्राप्तः तदभावः निलोपः ज्ञप् त ज्ञप्तः एते णिचि निष्ठान्तः वा निपात्यन्ते पक्षे दमितः शमितः पूरितः दासितः स्पाशितः छादितः ज्ञापितः इति ऋष्यमत्वरसङ्घुषास्वनाम् इति अग्रे सूत्रमस्ति अग्रिमकक्षायां पठामः श्रोत्रारुन्ते च निर्गुण्येर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्।